ृणुष्वनिशाधूला सूर्यस्य कवचम् शुभम् शरीरारोग्यदम् दिव्यम् सर्वसौभाग्यदायकम् सौभाग्यदायकम् दे ध्यात्वा सहस्र किरणम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटम् मे मिदच्युतिः नेत्रे दिनमनिः पातु श्रवणे वासरेश्वरः घ्राणम् घर्म दृणिः पातु वदनम् वेदवाहनः जिह्वाम् वे तु कण्ठम् मे सुरवन्दितः स्कन्दौ प्रभाकरः पातु पात। वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गाम् सकलेश्वरः सूर्यरक्षात्मसंस्तोत्रम् लिखित्वा पूज्यपत्रके ददाति यः करे तस्य पशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्य योजिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखम् पुष्टिम् च विन्दति